పాదారవింద శతకం మొదటి శ్లోకం నుంచి. మహిమ్నః పంథానం మదన పరిపంథి ప్రణయిని, మహిమ్నః పంథానం మదన పరిపంథి ప్రణయిని, ప్రభుర్నిర్ణేతుం తే భవతి యతమానోపి కతమః, ప్రభుర్నిర్ణేతుం తే భవతి యతమానోపి కతమః, తథాపి శ్రీకాంచీ విహృతిరసికే కోపి మనసో, తథాపి శ్రీకాంచీ విహృతిరసికే కోపి మనసో, విపాకస్త్వత్పాద స్తుతివిధిషు జల్పాకయతి మాం, విపాకస్త్వత్పాద స్తుతివిధిషు జల్పాకయతి మాం. గళగ్రాహీ పౌరందర పురవనీ పల్లవరుచాం, గళగ్రాహీ పౌరందర పురవనీ పల్లవరుచాం, ధృతప్రాధం యానామరుణమః సామాదిమ గురుః, ధృతప్రాధం యానామరుణమః సామాదిమ గురుః, సమింధే బంధూకస్తబక సహయుధ్వాదిశి దిశి, సమింధే బంధూకస్తబక సహయుధ్వాదిశి దిశి, ప్రసర్పన్ కామాక్ష్యాశ్చరణకిరణానామరుణిమా, ప్రసర్పన్ కామాక్ష్యాశ్చరణకిరణానామరుణిమా. మరాళీనాం యానాభ్యసనకలనామూలగురవే, మరాళీనాం యానాభ్యసనకలనామూలగురవే, దరిద్రాణాం త్రాణ వ్యతికరసురోద్యానతరవే, దరిద్రాణాం త్రాణ వ్యతికరసురోద్యానతరవే, తమస్కాండ ప్రౌఢి ప్రకటన తిరస్కార పటవే, తమస్కాండ ప్రౌఢి ప్రకటన తిరస్కార పటవే, జనోయం కామాక్ష్యాశ్చరణ నళినాయ స్పృహయతే, జనోయం కామాక్ష్యాశ్చరణ నళినాయ స్పృహయతే. వహంతి సైందూరీం సరణిమవనం రామరపురీ, వహంతి సైందూరీం సరణిమవనం రామరపురీ, పురంధ్రీ సీమంతే కవికమలబాలార్క సుషమా, పురంధ్రీ సీమంతే కవికమలబాలార్క సుషమా, త్రయీ సీమంతిన్యాస్తనతటనిచోళారుణపటీ, త్రయీ సీమంతిన్యాస్తనతటనిచోళారుణపటీ, విభాంతి కామాక్ష్యా పదనళిన కాంతేర్విజయతే, విభాంతి కామాక్ష్యా పదనళిన కాంతేర్విజయతే. ప్రణమ్రీభూతస్య ప్రణయకలహత్రస్తమనసः, ప్రణమ్రీభూతస్య ప్రణయకలహత్రస్తమనసः, స్మరారాతేశ్చూడా నియతి గృహమేధీహిమకరः, స్మరారాతేశ్చూడా నియతి గృహమేధీహిమకరः, యయోः సాంధ్యాం కాంతిం వహతి సుషమాభిశ్చరణయోः, యయోः సాంధ్యాం కాంతిం వహతి సుషమాభిశ్చరణయోः, స్తయోర్మే కామాక్ష్యా హృదయమపతంద్రం విహరతాం, స్తయోర్మే కామాక్ష్యా హృదయమపతంద్రం విహరతాం. యయోః పీఠాయంతే విబుధముకుటీనాం పటలికా, యయోః పీఠాయంతే విబుధముకుటీనాం పటలికా, యయోः సౌథాయంతే స్వయముదయభాజోః భణితయः, యయోः సౌథాయంతే స్వయముదయభాజోః భణితయः, యయోర్దాసాయంతే సరసిజ భవాద్యాశ్చరణయోः, యయోర్దాసాయంతే సరసిజ భవాద్యాశ్చరణయోः, तयोर्मे कामाक्ष्या दिनमनुवरीवर्तु हृदयं। स्तयोर्मे कामाक्ष्या दिनमनुवरीवर्तु हृदयं। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे। सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता। सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता। कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी। कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी। स्फुरन्ती कामाक्ष्याश्चरणरुचिसन्ध्या विजयते। स्फुरन्ती कामाक्ष्याश्चरणरुचिसन्ध्या विजयते। विरावैर्मञ्जीरैः किमपि कथयन्तीव मधुरं। विरावैर्मञ्जीरैः किमपि कथयन्तीव मधुरं। पुरस्तादानम्रे पुरविजयिनि स्मेरवदने। पुरस्तादानम्रे पुरविजयिनि स्मेरवदने। वयस्येव प्रौढा शिथिलयति या प्रेमकलः। वयस्येव प्रौढा शिथिलयति या प्रेमकलः। प्ररोहं कामाक्ष्याश्चरणयुगली सा विजयते। प्ररोहं कामाक्ष्याश्चरणयुगली सा विजयते। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः। स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः। स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः। भृतं कान्त्यम्भोभिर्विसृममकरन्दैः सरसिजैः। भृतं कान्त्यम्भोभिर्विसृममकरन्दैः सरसिजैः। विधत्ते कामाक्ष्याश्चरणयुगलं बन्धुपदवीं। विधत्ते कामाक्ष्याश्चरणयुगलं बन्धुपदवीं। रजःसंसर्गेऽपि स्थितमरजसामेव हृदये। रजःसंसर्गेऽपि स्थितमरजसामेव हृदये। वरं रक्तत्वेन स्थितमपि विरक्तैकशरणं। वरं रक्तत्वेन स्थितमपि विरक्तैकशरणम्। अलभ्यं मन्दानां दधदपि सदा मन्दगतिताम्। अलभ्यं मन्दानां दधदपि सदा मन्दगतितां। विधत्ते कामाक्ष्याश्चरणयुगमाश्चर्यलहरीं। विधत्ते कामाक्ष्याश्चरणयुगमाश्चर्यलहरीं। जटालमञ्जीर स्फुरदरुणरत्नांशुनिकरैः। जटालमञ्जीर स्फुरदरुणरत्नांशुनिकरैः। निषीदन्ती मध्ये नखरुचिझरी गाङ्गपयसां। निषीदन्ती मध्ये नखरुचिझरी गाङ्गपयसां। जगत्राणं कर्तुं मम जननि कामाक्षि नियतं। जगत्राणं कर्तुं मम जननि कामाक्षि नियतं। तपश्चर्यां धत्ते तव चरणपाथोजयुगली। तपश्चर्यां धत्ते तव चरणपाथोजयुगली। तुलाकोटिद्वन्द्व क्वणितफणिता भीतिवचसोः। तुलाकोटिद्वन्द्व क्वणितफणिता भीतिवचसोः। विनम्रं कामाक्ष्या विसृमरमहः पाटलितयोः। विनम्रं कामाक्ष्या विसृमरमहः पाटलितयोः। क्षणं विन्यासेन क्षपिततमः सोर्मे ललितयोः। क्षणं विन्यासेन क्षपित तमः सोर्मे ललितयोः पुनीयान्मूर्धानं पुरहर पुरन्ध्री चरणयोः पुनीयान्मूर्धानं पुरहर पुरन्ध्री चरणयोः भवानी द्रुह्येतां भवनिबिडितेभ्यो मम मुहुः भवानी द्रुह्येतां भवनिबिडितेभ्यो मम मुहुः तमो व्यामोहेभ्य स्तव जननि कामाक्षि चरणौ तमो व्यामोहेभ्यस्तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दु स्फुरणधरणाद्धूर्जटिजटा ययोर्लाक्षाबिन्दु स्फुरणधरणाद्धूर्जटिजटा कुटीराशोणाङ्कं वहति वपुरेणाङ्ककलिका कुटीराशोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापा प्रशमनधुरीणाः परशिवे परागास्ते पापा प्रशमनधुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवसा कणं लब्धुं येषां निजशिरसि कामाक्षि विवसा वलन्तो ह्यतन्वन्त्यहमहमिकां माधवमुखाः वलन्तो ह्यतन्वन्त्यहमहमिकां माधवमुखाः बलाकामालाभिर्नखरुचिमयीभिः परिवृते बलाकामालाभिर्नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले विनम्रस्वर्णारी विकचकच कालाम्बुदकुले स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः स्फुरन्तः कामाक्षि स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणः तटिल्लेखायन्ते तव चरणपाथोजकिरणः सरागः सद्वेषः प्रसृमर सरोजे प्रतिदिनं सरागः सद्वेषः प्रसृमर सरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकं कथं कारं मातः कथय पदपद्मस्तव सतां कथं कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणिं नतानां कामाक्षि प्रकटयति कैवल्यसरणिं जपालक्ष्मी शोणो जनित परमज्ञानलहरी जपालक्ष्मी शोणो जनित परमज्ञानलहरी विकासव्यासङ्गो विफलित जगज्जाड्यगरिमा विकासव्यासङ्गो विफलित जगज्जाड्यगरिमा मनः पूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा मनः पूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः तमस्काण्डद्रोही तव चरणपाथोजरमणः नमस्कुर्मः प्रेङ्खन् मणिकटकनीलोपलमहः नमस्कुर्मः प्रेङ्खन् मणिकटकनीलोपलमहः। पयोधौरिं खद्भिर्नखकिरणफेनैर्धवलिते पयोधौरिं खद्भिर्नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखा स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखा वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः वितर्कं कामाक्ष्याः सततमरुणिम्ने चरणयोः शिवे पाशायेतामलघुनि तमः कूपकुहरे शिवे पाशायेतामलघुनि तमः कूपकुहरे दिनाधीशायेतां मम हृदय पाथोजविपिने दिनाधीशायेतां मम हृदय पाथोजविपिने नभोमासायेतां सरसकवितारीति सरिति नभोमासायेतां सरसकवितारीति सरिति त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ त्वदीयौ कामाक्षी प्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षोजन्म द्वितयमिव मुक्ताश्रितमुमे शिवे वक्षोजन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षी प्रणतशरणं नौमि चरणं त्वदीयं कामाक्षी प्रणतशरणं नौमि चरणं नमस्यासं सज्जन्नमुचि परिपन्थि प्रणयिनी नमस्यासं सज्जन्नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोळत् कुरळकुल काळाहिशबले निसर्गप्रेङ्खोळत् कुरळकुल काळाहिशबले नखच्छाया दुग्धो दधिपयसि ते वैद्रुमरुचां नखच्छाया दुग्धो दधिपयसि ते वैद्रुमरुचां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं कटुदुरितकाकोलजनितं कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थि प्रियतमे महान्तं सन्तापं मदनपरिपन्थि प्रियतमे क्षणात्ते कामाक्षी त्रिभुवनपरितापहरणे क्षणात्ते कामाक्षी त्रिभुवनपरितापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसं पटीयां संलप्स्ये पदकमलसेवामृतरसं ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परितपति दृष्ट्वा नखरुचिं ययोश्चान्द्रीकान्तिः परितपति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे। जगन्नेदं नेदं परमिति परित्यज्ययतिभिः। जगन्नेदं नेदं परमिति परित्यज्ययतिभिः। कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ। कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ। गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते। गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते। गिरामैदं पर्यं तव चरणमाहात्म्यगरिमा। गिरामैदं पर्यं तव चरणमाहात्म्यगरिमा। कृतस्नानं शास्त्रामृत सरसि कामाक्षि नितरां। कृतस्नानं शास्त्रामृत सरसि कामाक्षि नितरां। दधानं वैसद्यं कलितरसमानन्दसुधया। दधानं वैसद्यं कलितरसमानन्दसुधया। अलङ्कारं भूमेर्मुनिजन मनश्चिन्मयमहा। अलङ्कारं भूमेर्मुनिजन मनश्चिन्मयमहा। पयोधेरन्तस्थं तव चरणरत्नं मृगयते। पयोधेरन्तस्थं तव चरणरत्नं मृगयते।